त्र्युत्तरशततमः सर्गः। ऐन्द्ररथकेतुपातनम्। लक्ष्मणेन तु तद्वाक्यं मुक्तं श्रुत्वा स राघवः सन्दथे परवीरघ्नोदनुराधाय वीर्यवान् रावणाय शरान् घोरान् विससर्ज च मुमुखे अथान्यं रथमारुह्य रावणो राक्षसाधिप अभ्यद्रवत काकुत्स्थं स्वर्भानुरिव भास्करं दशग्रीवो रथस्तस्थु रामं वज्रोपमैश्वरैः आजघान महाघोरैर्दाराभिर्वतो यदः दीप्तपावकसङ्काशैः शरैः काञ्चनभूषणैः निर्बिभेतरणे रामो दशग्रीवं समाहितं भौमौ स्थितस्य रामस्य रतस्थस्य च रक्षसः न समं युद्धमित्याहुर्देवगन्धर्वदानवाः शतो देवरश्रीमान् श्रुत्वा तेषामचोऽमृतम् आहूय मातलिं शक्रो वचनं चेदमब्रवीत् रथेन मम भूमिष्ठं शीघ्रं याहि रघुत्तमम् मातले भूतलं यातः कुरु देवहितं महत् इत्युक्तो देवराजेन मातलिर्देवसारथिः प्रणम्य शिरसा देवं ततो वचनमब्रवीत् शीघ्रं यास्यामि देवेन्द्र सारथ्यं च करोम्यहं ततो हयैश्च संयोज्य हरितैः स्यन्दनोत्तमं ततः काञ्चनचित्राङ्गः किङ्किणीशतभूषितः तरुणादित्यसङ्काशो वैदूर्यमयकूबरः सदश्वैः काञ्चनापीडैर्युक्तः श्वेतप्रकीर्णकैः हरिभिः सूर्यसङ्काशैर्हेमजालविभूषितैः रुक्मवेणुध्वज श्रीमान् देवराजरथोवरः देवराजेन सन्दिष्टो रथमारुह्य मातलिः अभ्यवर्तत काकुत्स्थमवतीर्य त्रिविष्टपात् अब्रवीच्छ तदा रामं सप्रतोदो रथे स्थितः प्राञ्जलिर्मातलिर्वाक्यं सहस्राक्षस्य सारथिः सहस्राक्षेण काकुत्स्थरथोऽयं विजयायते दत्तस्तव महासत्त्व श्रीमन्शत्रुनिबर्हण इदमैन्द्रं महाच्छापं कवचं चाग्निसन्निभं शरश्चादित्यसङ्काशाः शक्तिश्च विमलाशिता आरोह्येमं रथं वीरा राक्षसं जहि रावणं मया सारथिना राजन् महेन्द्र इव दानवान् इत्युक्तः सम्परिक्रम्य रथं समभिवाद्य च आरुरोह तदा रामो लोकान् लक्ष्या विराजयन् तद्भवुवाद्भुतं युद्धं तुमुलं रोमहर्षणं रामस्य च महाबाहो रावणस्य च रक्षसः स गान्धर्वेण गान्धर्वं दैवं दैवेन राघवः अस्त्रं राक्षसराजस्य जघान परमास्त्रवित् अस्त्रं तु परमं घोरं राक्षसं राक्षसाधिपः ससर्ज परमक्रुद्धः पुनरेव निशाचरः ते रावणधनुर्मुक्ताः शराः काञ्चनभूषणाः अभ्यवर्तन्त काकुत्स्थं सर्पा भूत्वा महाविषाः ते दीप्तवदनादीप्तं वामन्तो ज्वलनं मुखैः राममेवाभ्यवर्तन्त व्यादितास्या भयानकाः तैर्वासुकिसमस्पर्शैर्दीप्तभोगैर्महाविषैः दिशश्च सन्तताः सर्वाः प्रदिशश्च समावृताः तान् दृष्ट्वा पन्नगान् रामः समापतत आहवे अस्त्रं गारुत्मतं घोरं प्रादुश्चक्रे भयावहं ते राघवशरामुक्ता रुक्मपुङ्खाः शिखिप्रभाः सुपर्णाः काञ्चना भूत्वा विचेरुः सर्पशत्रवः ते तान् सर्वान् शरान् जग्नुः सर्परूपान् महाजवान् सुपर्णरूपा रामस्य विशिखाः कामरूपिणः अस्त्रे प्रतिहते क्रुद्धो रावणो राक्षसाधिपः अभ्यवर्षत्तदा रामं घोराभिः शरवृट्टिभिः ततः शरसहस्रेण राममक्लिष्टकारिणं मर्दयित्वा शरोखेन मातलिं प्रत्यविद्यत चिच्छेदकेतुमुद्दिश्य शरेणैकेन रावणः पातयित्वा रथोपस्थे रथात् केतुं च काञ्चनम् ऐन्द्रानपि जघानाश्वान् शरजालेन रावणः तद्दृष्ट्वा सुमहत्कर्म रावणस्य दुरात्मनः वेषेदुर्देवगन्धर्वा दानवाश्चारणैः सह राममार्तं तदा दृष्ट्वा सिद्धाश्च परमर्षयः यथिता वानरेन्द्राश्च बभूवुः स विभीषणाः रामचन्द्रमसन्दृष्ट्वा ग्रस्तं रावणराहुणा प्राजापत्यं च नक्षत्रं रोहिणीं शशिनः प्रियां समाक्रम्य बुधस्तस्थो प्रजानाम शुभावहः साधूम परिवृत्तोर्मिः प्रज्वलन्निव सागरः उत्पपात तदा क्रुद्धः स्पृशन्निव दिवाकरं शस्त्रवर्णः सुपुरुषो मन्दरश्मिर्दिवाकरः अदृश्यत कबन्धाङ्कः संसक्तो धूमकेतुना कोसलानां च नक्षत्रं व्यक्तमिन्द्राग्निदैवतम् आक्रम्याङ्गारसंसक्तौ विशाखमपि चाम्बरे दशास्यो विंशतिभुजः प्रगृहीतशरासनः अदृश्यत दशग्रीवो मैनाक इव पर्वतः
निरस्यमानो रामस्तु दशग्रीवेण रक्षसा नाशक्नोदभिसन्धातुं सायकान्द्रणमूर्धनि स कृत्वा भ्रुकुटिं क्रुद्धः किञ्चित् संरक्तलोचनः जगाम सुमहाक्रोधं निर्दहन्निव चक्षुषा। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रकायां संहितायां युद्धकाण्डे ऐन्द्ररथकेतुपातनन्नाम 300तमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।